श्री राम राम रघुनंदन राम राम, श्री राम राम भरताग्रज राम राम, श्री राम राम रण कर्कश राम राम, श्री राम राम शरणं भव राम राम। अयि राष्ट्रभक्ताः रामभक्ताः वार्तावली प्रियदर्शकाः, वार्तावल्याः 24,200 प्रथमे अथ वार्तावल्याः सपादचतुश्शततमे अंके तत्र भवतां सर्वेषामपि स्वागतम्। एषः अहम् अस्मि गवीशद्विवेदी। अहं नीतीश भारद्वाजः अपि आङ्ग्लनववर्षस्य शुभकामनाः प्रकटयन् सर्वान् सुहृद्दर्शकान् अभिवादये। दर्शकाः, वार्तावल्याः एतस्मिन् अभिनवे अंके यथाक्रमं सुभाषितं, प्रवाहिवार्ताः, वृत्तविशेषं, विशेषसंवादम् अथ सङ्गीतनिर्झरीम् अपि प्रस्तोष्यामः। भवन्तः सर्वेपि प्रार्थ्यन्ते यत् अस्माभिः सह सन्तः देशस्य एकमात्रं साप्ताहिकं वार्तावली कार्यक्रमं पश्यन्तु, क्रमानुसारम् आस्वादयन्तु च एतदङ्कीयं सुभाषितम्। ज्येष्ठत्वं जन्मना नैव गुणैर्ज्येष्ठत्वमुच्यते, गुणात् गुरुत्वमायाते, दुग्धं दधिघृतं क्रमात्। महानता मनुष्य को मात्र जन्म लेने से नहीं मिलती है, महानता मनुष्य को उसके गुणों से प्राप्त होती है। जैसे दूध से गुरुतर होकर क्रमशः दही और फिर दही से घी बनता है। Greatness doesn't come by birth. Greatness is decided by the qualities of a person. Just as milk transforms into curd and curd into ghee, adding further value. सत्यमेव, जीवनं गुणाः च आचरणेन परिशुद्धाः भवन्ति, अनुभवस्य च माहात्म्यं भवति मानवजीवने। सत्यम्, अनुभवाधारेण कालक्रमेण च जगति वार्ताक्रमः अपि संसरति। एतमेव साप्ताहिकं वार्ताक्रमं वयं प्रदर्शयामः प्रवाही वार्ता माध्यमेन। प्रधानमंत्री नरेंद्र मोदी बुधवासरे तिरुचिरापल्ली इत्यत्र अन्ताराष्ट्रिय विमानपत्तने नवनिर्मितं टर्मिनल भवनम् उद्घाटितवान्। एतत् टर्मिनल भवनम् 11,000,00,000-रूप्यकैः विकसितम्। एतस्य च नूतनान्ताराष्ट्रिय भवनस्य वार्षिकी यात्रिक्षमता 44 लक्षाधिका अस्ति। हर्षोल्लासेन देशे आचरितः 24,200तमः नूतनः वर्षः। वर्षस्य प्रथमे दिने भारतीयान्तरिक्षानुसन्धानसङ्घटनेन एक्स्रे पोलिरिमीटर सैटेलाइट एक्सपोसेट इति उपग्रहः सफलतया प्रक्षेपितः। एतत् भारतस्य प्रथमं पोलिरिमीटर अर्थात् प्रकाशीयावर्तनमापकाभियानमस्ति। एक्स्रे इति प्रक्रिया स्रोतसां ब्लैक होल इत्येतस्य च गूढरहस्योद्घाटने क्रियेत सहायताम्। भारतीयान्तरिक्षानुसन्धानसङ्घटनेन शनिवासरे स्वीयप्रथमं सौराभियानम् आदित्य L1 इत्येतत् अन्तिमकक्षायां स्थापितम्। लेग्रेन्ज 1 इत्यस्य बिन्दुमध्ये हेलो ऑर्बिट कक्षातः एषः उपग्रहः करिष्यति सूर्यस्य अध्ययनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः नेपालयात्रायाम् आसीत्। भारतस्य अनुदानसहायताद्वारा निर्मितायाः पुनर्निर्माणपरियोजनायाः कृतवान् उद्घाटनम्। भारतेन नेपालस्य भूकम्पप्रभावितेषु क्षेत्रेषु पुनर्निर्माणाय 100 कोटिमितः राशिः उद्घोषितः। उत्तरभारते शैत्यप्रकोपः अनुवर्तमानः। ऋतुविज्ञानविभागेन शनिवासरे केषुचित् राज्येषु दिवसद्वयं यावत् नारङ्गवर्णीयसञ्चेतना अस्ति प्रकटिता। अत्यन्तं निहारस्य अपि सञ्चेतना। संस्कृतभाषायाः प्रतिष्ठितायाः सुधर्मा दैनिकवार्तापत्रिकायाः नूतन दिनदर्शिन्याः लोकार्पणम् अभवत्। दिनदर्शिन्याः लोकार्पणं मैसूरु महाराजः श्री यदुवीरकृष्णदत्त चामराजः ओडयेर् वर्यः कृतवान्। सभायाः अध्यक्षं विदुषा HV नागराजवर्येण निर्व्यूढम्। मैसूरु सांसदः प्रतापसिंहः अपि अत्रावसरे उपस्थितः जातः। जनवरी मासस्य 5मे दिनाङ्के योगदा सत्संग सोसाइटी इत्यस्याः संस्थायाः संस्थापकस्य परमहंस योगानन्दस्य जन्मजयन्त्यवसरे नोएडा स्थिते आश्रमे क्रियायोगपाठमालायाः नूतनस्य हिन्दी संस्करणस्य लोकार्पणम् अभवत्। हिन्दी भाषायां प्रकाशितस्य एतस्य नूतन संस्करणस्य विमोचनं योगदा सत्संग सोसाइटी इत्यस्याः संस्थायाः वरिष्ठः सन्यासी स्वामी ईश्वरानन्द गिरिः अकरोत्।
लेबनान इत्येतं यावत् प्राप्तः इस्राएल हमास संघर्षः। बैरूत इत्यत्र हमासस्थले इस्राएल देशस्य आक्रमणे हमासस्य उपप्रमुखं सालेह अल अरौरी इत्येतं समेत्य अन्येऽपि मृताः आसन्। हिजबुल्ला प्रमुखः हसन नसरुल्ला इत्यसौ उक्तवान् यत् हमास नेतुः सालेह अल अरौरी इत्यस्य हत्यायाः प्रतीकारः यदि न स्वीकृतः चेत् लेबनान देशस्य मानमर्दनम् इव भविष्यति। भारत ऑस्ट्रेलिया महिलादलयोः 20-20 शृङ्खलायाः प्रथमस्पर्धा भारतीयदलेन 9 स्तोभैः विजिता। मुम्बै स्थिते जीवाई पाटिल क्रीडाङ्गणे भारतीयदलेन पणकं विजित्य कन्दुकक्षेपणस्य निर्णयः स्वीकृतः आसीत्। ऑस्ट्रेलियादलेन स्पर्धायाम् 41 धावनाङ्काः समर्जिताः। तत्रैव भारतीयदलम् एकस्तोभहानिपुरस्सरं लक्ष्यं पूरितवत्। प्रवाहि वार्तानाम् अनन्तरमेव केन्द्रजप्रभागे एव अस्ति क्रमः वृत्तप्रस्तुतेः। वृत्तं च अस्ति अद्य श्रीरामधाम्नि अयोध्यानगर्याम् आधारितं। तत्र भगवतः प्राणप्रतिष्ठायाः पूर्वं नैकानि विकासकार्याणि सन्ति क्रियमाणानि। यास्यामि यत्रासौ वर्तते लक्ष्मणप्रियः नायोध्या तं विनायोध्या सायोध्या यत्र राघवः। भारतस्य रोमे रोमे रमते प्रभुः श्रीरामः। पुरुषोत्तमः श्रीरामः, भगवत्स्वरूपः श्रीरामः, सनातनस्य आदर्शरूपः प्रभुः श्रीरामः। एतस्य एव भगवत्स्वरूपस्य प्रभुः श्रीरामस्य बालस्वरूपस्य यदा 24-2000 जनवरी मासिके 22 दिनाङ्के अयोध्यानगरे विधास्यते प्राणप्रतिष्ठा, तदा तु भारताय, भारतस्य संस्कृत्यै अथ सकले अपि भूभागे निवसद्भ्यः सनातनधर्मावलम्बिभ्यः श्रीरामानुयायिभ्यः श्रद्धालुभ्यः भवेत् सः दिनाङ्कः ऐतिहासिकः, अद्भुतः अथ अविस्मरणीयः। ततः पूर्वं तु सनातन संस्कृति संवलिता त्रेतायुग संकल्पना समाना सज्जिता क्रियमाणा अस्ति सरयू नदी तटे स्थिता दिव्या भव्या च भगवतः श्रीरामस्य जन्मभूमिः अयोध्या नगरी। प्राचीन काल में अयोध्या नगरी कैसी थी, इसका वर्णन खुद महर्षि वाल्मीकि जी ने विस्तार से किया है। उन्होंने लिखा है, कोसलो नाम मुदितः भीतो जनपदो महान निविष्ट सरयू तीरे प्रभुत धन धान्यवान। देशस्य सांस्कृतिक धार्मिक राजधान्याम् अयोध्यानगर्यां प्रभोः श्रीरामस्य नयनाभिरामं तीर्थस्थलीयं मन्दिरं नयनगोचरीकर्तुं जगतः रामभक्तवत्सलाः यथा सारल्येन एव समागच्छेयुः, तदर्थं तत्र अयोध्यानगरे अनेकानि परियोजनाकार्याणि सजवं सन्ति प्रवर्तमानानि। नातिचिरमेव प्रधानमन्त्री नरेन्द्र मोदी तत्र रामजन्मभूमौ अयोध्यानगरे अयोध्याधाम जंक्शन इति रेलस्थात्रस्य उद्घाटनं समाचरितवान्। तावत् प्रधानमन्त्री नरेन्द्र मोदी तत्र रामजन्मभूमौ भारतीय संस्कृति समन्वितस्य महर्षि वाल्मीकि अन्ताराष्ट्रिय विमानपत्तनस्य अपि उद्घाटनं विहितवान्। श्रीरामाभिज्ञान संभृतां सनातन परंपरा समन्वितां नित्यं नूतनतां प्राप्तवतीं रामजन्मभूमिम् अयोध्यां विलोक्य श्रद्धान्विताः श्रद्धालवः महत् उत्साहिताः सन्ति।
प्रभु श्रीरामस्य जन्मभूमौ अयोध्यानगर्यां श्रीराममन्दिरनिर्माणकार्यं यदा सम्पत्स्यते तदा सकलजगतः रामभक्तवत्सलाः रामरूपदर्शनार्थम् अयोध्यानगरीं यास्यन्ति। सकले अपि विश्वे भारतीय सनातन संस्कृतेः एकम् अद्भुतम् अभिज्ञानं प्रसरिष्यति। इदमित्थं च निर्माणाधीनं प्रभु श्रीरामस्य महामन्दिरम् एतत् भारतीय धर्म संस्कृति सभ्यतायाः प्रचार प्रसारे नूनमेव महत्वपूर्णां भूमिकां निभालयिष्यति। वार्तावलीवृत्तं डीडी न्यूज़। जयतु जयतु भव्या दिव्या च अयोध्यानगरी विजयन्तां च श्रीरामभक्ताः। आम्, अधुना समयः आगतः तृतीयप्रभागस्य। वार्तावल्याः तृतीयप्रभागे अद्य संवादातिथिः अस्ति देहलीस्थितस्य श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य वरिष्ठाचार्या प्रोफेसर सुजाता त्रिपाठीवर्या। नमस्कारः महोदये, वार्तावली कार्यक्रमे भवत्याः हार्दिकं स्वागतं करोमि। धन्यवादः, नमस्कारः महोदये। सर्वादौ तु एतत् ज्ञातुम् इच्छामि यत् भवती संस्कृताध्ययनम् अध्यापनं च प्रति कथं रुचिमती सञ्जाता, तद्विषये कृपया अस्माकं दर्शकान् बोधयतु। अनेन मञ्चमाध्यमेन भवत्याः सहयोगेन संस्कृतविषये मया चर्चा क्रियते, तत्र अहम् आत्मनः सौभाग्यं मन्ये। तत्र प्रथमतः अहं निवेदयामि तत्र यत् मम परिवारः संस्कृतपरिवारः आरम्भतः आसीत्। मम पितामहः आचार्य रमाकान्त उपाध्याय महाभागः आसन्। यैः दयानन्दचरित महाकाव्यं प्रभृति अनेके ग्रन्थाः रचिताः। तदनु मम पितृचरणाः प्रोफेसर वाचस्पति उपाध्यायः आसन्। एषां समग्रमपि जीवनं संस्कृताम् एव आसीत्। अतः तेषाम् उपदेशेन संस्कृताध्ययने मम अभिरुचिः जाता। तेषां कृपया एव अद्यापि मम प्रयासः प्रायः समयः संस्कृताध्ययने एव समर्पितो अस्ति। अस्तु महोदये, तावत् एतदपि ज्ञातुम् इच्छामि यत् नूतन राष्ट्रीय शिक्षा नीतौ तत्र संस्कृतम् अधिकृत्य किम् आवश्यकं परिवर्तनं जातमस्ति, अथ तदनुसारं भवतीभ्यः कथं पाठ्यक्रमेषु कथं परिवर्तनं समाचरितम्, अथ तेन छात्रैः पाठ्यक्रमे परिवर्तनेन छात्राः कथं लाभान्विताः भवन्ति इति वदतु कृपया। शोभनम्। यद्यपि संस्कृत भाषा सरला भावबोधिनी वर्तते, तत्र बहवः ग्रन्थाः वर्तन्ते। तत्र विभिन्नाः विषयाः महता समारम्भेन विचारिताः सन्ति। तेषाम् अध्ययनार्थं बहुकालः अपेक्षते, अधिकः समयश्च अपेक्षते, क्वचित् काठिन्यमपि उपलभ्यते। अतः तेषां सम्यक् सरलतया ज्ञानार्थं समयानुरूपं पाठ्यक्रमस्य किमपि विशिष्टं स्वरूपं परिकल्पनीयम् आसीत्। तर्हि तदेव अस्माभिः सर्वविधस्य ज्ञानस्य समावेशार्थं नवीनः पाठ्यक्रमः राष्ट्रीय नूतन शिक्षा नीतौ संस्थापितः। अतः अस्य परिणामः वर्षद्वय अभ्यन्तरमेव अवलोकितः यत् अनेन पाठ्यक्रमेण छात्राणां ज्ञानस्य अतीव विकासः अवलोकितः। किञ्च सर्वकारेण आयोजितः बहव्यः प्रतियोगिता परीक्षा उत्तीर्णैः कृताः, तथा च बहवः अन्तर विषयाः छात्रैः परिशीलिताः अपि। तेन अन्ताराष्ट्रीय विषयेषु अपि तेषां ज्ञानं संवर्धतितम् इति मया अनुभूतं। तदेव शोभनम् अस्ति एतत् दृष्ट्या। कथं छात्राणां कृते एषः पाठ्यक्रमः लाभप्रदः अस्ति इति कथमपि एकमपि उदाहरणमस्ति तर्हि एव यत् अन्तर्विषयः छात्रैः परिशीलिताः सन्ति, तत्र अन्ताराष्ट्रीय विषयेषु अपि तेषां ज्ञानं संवर्धितम् इति अनुभूतम् अस्ति। अस्तु, इतः पूर्वम् अन्तर्गते अन्ताराष्ट्रीय विषयेषु अपि तेषां ज्ञानं संवर्धितं जातः।
अस्तु महोदये, बहुशोभनम्। आधुनिके काले उत उदीयमाने भारते प्रतिभासम्पन्नानां छात्राणाम् उत यूनां कृते अत्र संस्कृतस्य कः लाभः अस्ति, संस्कृतं कथम् उपकारकं भवितुम् अर्हति इति छात्राणां मनसि, अभिभावकानां मनसि अपि एषः विचारः समायाति। तर्हि तदर्थं भवती किं चिन्तयति? बहु शोभनम्, अतीव प्रासङ्गिकः प्रश्नः। यूनां कृते आधुनिककाले समाजे बहुधा अवलोक्यते लता, यत् धनिकोऽपि जनाः अपेक्षानुसारं सुखपूर्वकं जीवनं न यापयन्ति अद्यत्वे। कश्चित् पुत्रादिकं समीचीनं न भवति, कश्चित् स्वास्थ्यं समीचीनं न भवति, एवं च सत्सु अपि सुख साधनेषु ते प्रायः दुःखयुक्ता एव परिलक्ष्यन्ते। तेषां कृते कश्चित् भौतिकः उपायः समर्थो न भवति येन तेषां दुःखविमोचनं भवेत्। दुःखविमोचनम् एव परं सुखम्। अतः तेषां सम्यक् सुखीकरणार्थं संस्कृत साहित्ये निहितं यत् आध्यात्मज्ञानं तदेव उपयोगी भवति। तत्तु संस्कृत साहित्य अधीनम् एव भवति। रामायणं, गीता, महाभारत आदीन् च प्रत्यक्षं विलोक्यते। स्वास्थ्यदृष्ट्या अपि आयुर्वेद शास्त्राणां तत्र नैके दृष्टान्तः सन्ति। युवां कृते चित्ताकर्षकाः भवन्ति। यथा आयुर्वेद शास्त्रस्य गुरुशिष्य संवादस्य अयं प्रसङ्गः सर्वथा उपयुक्तम् अस्ति। शिष्यः पृच्छति, कः अरुक्, कौन निरोगी है, कः अरुक्, को रुक् इति प्रसङ्गः अस्ति। तदा गुरुः उत्तरयति, हित भुक्, मित भुक्, ऋतु भुक्। यदि वयम् इमं दृष्टान्तं सततम् अनुसरामः लता, तर्हि आरोग्यपूर्णं जीवनं लभामहे। आरोग्यमेव परमं सुखम्। अतः सर्वासु अवस्थासु संस्कृताध्ययनं हितकारी वर्तते। तस्य यदि आरम्भतः अभ्यासः विधीयते तर्हि बाल्यकालात् वृद्धावस्थापर्यन्तं संस्कृतम् अपरिहार्यं भवति। अतः मम निवेदनम् अस्ति यत् सर्वैः संस्कृतं पठनीयं सुखार्थम्। अस्तु महोदये, आजीविकोपार्जनार्थं तु संस्कृतम् अस्ति एव। तत्र भवती एतदपि वदति यत् सन्तोषाय, मनसः सुखाय, शान्तिप्राप्त्यर्थमपि संस्कृतं लाभप्रदं भविष्यति, अतः संस्कृतं पठनीयमिति। तत्र अन्ते एतत् ज्ञातुमिच्छामि यत् संस्कृताध्ययने रतेभ्यः छात्रेभ्यः, संस्कृतानुरागिभ्यः च जनेभ्यः तत्र संस्कृताध्ययनाय भवती किं सन्देशं प्रदास्यति इति कृपया वदतु। विना वेदं, विना गीतां, विना रामायणं कथां, विना कविं कालिदासं भारतं भारतं नहि। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतम भाषा अस्ति। बहु शोभनम्। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतम भाषा अस्ति। वेदाः, भगवद्गीता इत्यादि समस्तमपि प्राचीनं साहित्यं संस्कृत भाषायामेव विरचितम् अस्ति। सत्यम्। यथा चरक सुश्रुतयोर आयुर्वेदः, भारद्वाजस्य विमानशास्त्रं, कणादस्य परमाणुविज्ञानं, गौतमस्य तर्कविद्या, शुल्बसूत्राणां ज्यामिति विज्ञानं, आर्य ज्योमेट्री ज्यामिति विज्ञानम्, आर्यभट्टस्य खगोलशास्त्रम् इत्येवम् आदीनि अनेकानि विज्ञानानि शास्त्राणि च संस्कृत भाषायामेव उपनिबद्धानि। अद्यापि राजनीतिविषये, शास्त्रतन्त्रविषये च कौटिल्यस्य अर्थशास्त्रं, मनुस्मृतिश्च मार्गप्रदर्शके स्तः। अतः आधुनिक ज्ञान विज्ञानम्, अर्थशास्त्रं, गणित विज्ञानम् इत्यादि मम निवेदनम् अस्ति इति। सर्वे विषयाः संस्कृत शास्त्रस्य मूल ग्रन्थान् आधारीकृत्य अध्ययनं च विधेयं। यतः यत् किमपि ज्ञानं स्यात् तत् परमार्थिकं भवेत्, प्रामाणिकं भवेत्, उपकारकं च भवेत्। अहम् एवमपि चिन्तयामि यत् संस्कृत भाषायाः अध्यापनम् आरम्भतः एव, अर्थात् प्रथम कक्षातः एव कर्तव्यं, यत् संस्कृतस्य निभ्रान्तं पुष्कलं ज्ञानं च भविष्यति। संस्कृत भाषा न केवलम् उच्चारणे सर्वोत्कृष्टा, अपितु मधुरा दिव्या च।
इदं विशेषतः ध्यातव्यं यत् संस्कृत मन्त्रोच्चारणेन ध्वनिनां नाडीतन्त्रस्य च सम्यक् परिशोधनं भवति, येन शरीरस्य रक्तसञ्चारः सम्यक् भवति। अतः स्वास्थ्यदृष्ट्या अपि इयं भाषा अपेक्षिता वर्तते। अतएव महामृत्युञ्जय मन्त्रः सर्वत्र प्रसिद्धः वर्तते। पाश्चात्यदेशेषु अपि संस्कृत मन्त्रोच्चारण अभ्यासः प्रथमकक्षातः एव कार्यते विभिन्न संस्थानेषु विद्यालयेषु च। इयं भाषा सर्वहिताय वर्तते, अतः सर्वैः अपि अस्याः अभ्यासः करणीयाः। तत्र वसुधैव कुटुम्बकं ध्येयवाचमपि वर्तते। तथा च यत्र विश्वं भवति एकनीडम् इति अस्माकं ऋषीणां प्राचीनः सन्देशः अपि। वयं मन्यामहे संस्कृतविद् संस्कृतो भवति, संस्कृतविद् संस्कृतो भवति, यश्च दैववाचमधीते स देव एव भवति। केनचित् सत्यमेव उक्तं, ते देवाः नररूपेण विहरन्ति महीतले, ये व्याकरण संस्कार प्रतिपन्न मुखाः नराः। धन्यवादः। अस्तु महोदये, भवती अत्र सन्देशं प्रयच्छति छात्रेभ्यः यत् ते संस्कृतं तु पठन्तु एव, तेन सह संस्कृतस्य सम्भाषणमपि कुर्वन्तु इति। एषः एव भवत्याः सन्देशः। तत्र वार्तावली कार्यक्रमाय भवती समयं कल्पितवती, तदर्थं भवत्यै भूरिशः धन्यवादान् समर्पयामि। नमस्कारः। नमस्कारः, धन्यवादः। ज्ञानप्रदः आसीत् एषः संवादः। दर्शकाः, एवमेव नित्यं वयं तृतीयप्रभागे विशिष्टजनैः सह संवादं विधाय ज्ञानस्य परम्परां परिवर्धयामः। दर्शकाः, सङ्गीतम् अस्माकं जीवनं सुखमयम् आनन्दमयं च करोति। एतदर्थमेव वार्तावलीदलं भवतां मनोविनोदाय प्रतिसप्ताहं सङ्गीतनिर्झरीरूपेण विभिन्नस्तोत्राणि किं वा संस्कृतगीतानि प्रस्तौति। आम्, एतस्मिन् अङ्के शृणुमः माधवी मधुकर स्वरसमन्वितं महर्षि वेदव्यास रचितं श्रीरामाष्टकम् एतत्। भजे विशेष सुन्दरं समस्त पापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयं जटाकलापशोभितं समस्त पापनाशकं स्वभक्तभीतिभञ्जनं भजेह राममद्वयं। राम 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 राम। निजस्वरूप बोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह राममद्वयं। सह प्रपञ्चकल्पितं यनामरूपवास्तवं निराकृतिं निरामयं भजेह राममद्वयं। राम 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 राम। प्रिय वीक्षकाः, भवदीयानि प्रतिस्पन्दनानि प्रतीक्ष्यन्ते अस्माभिः इति तु भवन्तः जानन्ति एव। अतः प्रार्थयामहे यत् भवन्तः नित्यं प्रतिक्रियाः प्रेषयन्तु। अनेन निवेदनेन सह अधुना अर्धहोरावधिकं वार्तावल्यङ्कम् उपसंहरामः। प्रयामः च आगामिनम् अङ्कं भवत् समक्षम् आनेतुं। तावत् शुभं भवतु, मङ्गलं भवतु। नमो नमः।